आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेतु दिवाकरः। प्रियाः श्रोतारः, भगवते श्रीसूर्याय प्रणति पुरस्सरम् एतस्मिन् संस्कृतसाप्ताहिकी कार्यक्रमे भवतां समेषां हार्दं स्वागतं व्याहरामि। इयमहं कार्यक्रमस्योद्घोषिका ऋचा झा। श्रोतारः, जानीमो एव वयं यत् सद्यः एव उत्तरायणकालस्य आरम्भः जातः। अतः रवेः संक्रमणं राशौ जातम्, यस्मात् जनैः लोहड़ी, बिहु, मकरसंक्रान्ति, पोंगल इत्युत्सवाः आचरिताः आसन्। एते उत्सवाः प्रकृतेः कृषकाणां च सम्माननस्य प्रतीकभूताः सन्ति। आशासे यत् एतानि पर्वाणि भवतां जीवने सुखं, शान्तिं, समृद्धिं च आनेष्यन्ति। श्रोतृवृन्दाः, आगच्छन्तु अविलम्बं कार्यक्रमस्य शुभारम्भं कुर्मः। सूर्यस्य प्रकाशसदृशं सुभाषितं शृण्मः, यत् प्रस्तौति मम सहयोगी पुनीतत्रिपाठी। ध्यायेत् सूर्यमनन्तकोटिकिरणम् तेजोमयं भास्करम् भक्तानामभयप्रदं दिनकरम् ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिम् भक्ताभीष्टवरप्रदं दिनमणिम् मार्ताण्डमाद्यं शुभम्। अहो, समीचीनम्, धन्यवादाः भवते। भोः श्रोतृवृन्दाः, अधुना क्रमो वर्तते प्रसङ्गप्रभागस्य, यत्र सूर्याष्टकं प्रस्तौति मम सहयोगिनी रिङ्कू जोशी। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर, दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। अतिसुन्दरम्। श्रोतारः, एतस्मिन्नेव क्रमे अधुना साप्ताहिकी वार्ताप्रभागे शृण्वन्तु मुदिता वेताल इत्यनया देशविदेशेभ्यश्च चिताः काश्चन प्रमुखाः घटनाक्रमाः। अयि श्रोतृजनाः, यथा श्रुतम् अस्माभिः यत् तमसो मा ज्योतिर्गमय, अतः प्रभागोऽयम् अपि एवमेव वर्तते। तर्हि आयान्तु शृण्मः अद्यतनीयः विशिष्टसंवादः अस्माकं सहयोगिन्या निधिः झा इत्यनया सह। साधूनां दर्शनं पुण्यं, पुण्यभूता हि साधवः। अयि मे प्रियाः श्रोतारः, सज्जनाः हि ज्ञानमार्गस्य परमनिदानभूताः भवन्ति। अतः अद्य ज्ञानविज्ञानप्रभागे अस्माभिः साकं सन्ति श्रीमन्थनगाला महाभागाः। एते केन्द्रीयसंस्कृतविश्वविद्यालयतः विद्यावारिधिं कुर्वन्तः सन्ति। सुहृदयाः बालकाः अपि संस्कृतं श्रावं धन्यत्वमाप्नुयुः, येन निखिलमेव जगत् संस्कृतं सम्भवेदिति विचिन्त्य मन्थनमहाभागाः सम्प्रति कुन्द कहान दिगम्बर जैन मुमुक्षु आश्रमे संस्कृतं पाठयन्ति। भवतां प्रणतिपुरस्सरम् इयमहं निधिजाः आकाशवाणी पक्षतः स्वागतं व्याचष्टे। धन्यवादाः, नमामि च।
आदौ तावत् प्रथमः प्रश्नः, कथं भवदीया रुचिः संस्कृते समुत्पन्ना? ऐदमप्राथम्येन तु अहमत्र आहूतः, तदर्थमेव पुनः धन्यवादाः विज्ञाप्यन्ते। अपि च बाल्यकालादेव पित्रोः उपदेशात् आचरणाच्च धर्मस्य अभ्यासः तु आसीदेव। रुचिरपि धर्मशास्त्राणाम् अध्ययने पूर्वमेव आसीत्, परन्तु शास्त्राणाम् अध्ययनं कर्तव्यं, तदर्थं जयपुरे एकं किञ्चित् गुरुकुलमेव प्रचलति इति विज्ञाय मम बाल्यकालादेव रुचिः आसीत् यदहं तत्र गत्वा एकवारं पठेयम्। परन्तु यथा भवन्तः जानन्ति एव यत् मुम्बैनगर्यामेव मम बाल्यकालस्य समयः तत्र यापितस्य अभवत्। अतः तत्र तु आङ्ग्लभाषायाः एव प्राधान्यम्, अपि हिन्दीभाषायाः अपि मुम्बय्य हिन्दी इति उच्यते, तर्हि शुद्धायाः तत्र हिन्दीभाषायाः अभ्यासः नैव आसीत्। अतः यदा अहं जयपुरं प्राप्नुवं तत्र साक्षात् एतादृशीं शुद्धां हिन्दीं भाषां वीक्ष्य एव पूर्वं हृदये कम्पोऽभूत्। अनन्तरं संस्कृतस्य अध्ययनमपि कठिनम् अस्ति इति ज्ञात्वा कदाचित् मनसि दुःखमपि आसीत्, परन्तु पूर्वमेव मुम्बैतः एकं निर्धारणं विधाय अहं तत्र गतवान्, यत्किञ्चिदपि भवतु नाम शास्त्रस्य अध्ययनं तु मया कर्तव्यमेव, यतोहि जैनशास्त्राणाम् अध्ययने मम महती रुचिः आसीत्। अपि च अनुवादेषु केचन भिन्नम् अनुवादं कुर्वन्ति, अन्ये च किञ्चित् अन्यमेव अर्थं तत्र स्वीकुर्वते इति दृष्ट्वा मम मनसि सापि महती एव इच्छा आसीत् यदहं मूलतः एव तस्य अध्ययनं कुर्याम्। अतः तदध्येतुं लघुसिद्धान्तकौमुद्याः साक्षात् हलन्त पुल्लिङ्गप्रकरणमासीत् प्रथमवर्षे एव। तत्र सूत्रमासीत् होढः हस्यढः स्यात् झलिपदान्ते च। तर्हि अहम् आवर्षमेव नैकान् तत्र अग्रजान् अपि पृष्टवान्, परन्तु तस्य सम्यक् उत्तरं किमस्ति तद् नैव अवगन्तुम् अशक्नुवम्। परन्तु तद् पठन् पुनः नाम पौनःपुन्येन वारं वारं तदेव प्रकरणम् अहं नैकवारं पठितवान्। अपि च तत्र अर्कनाथचौधरीगुरवः सन्ति, तेषामेव तत्र लघुसिद्धान्तकौमुद्याः पुस्तकमासीत्। तर्हि तदाश्रित्य एव अहं तत्र वर्षस्य अन्तं यावत् किञ्चित् अवगन्तुं प्रारब्धवान्। अनन्तरं वरिष्ठ उपाध्यायकक्षायां तत्र द्वयोः गुरोः तत्र साक्षात् सन्निधिः प्राप्ता, येषाम् उपकारादेव मम संस्कृतजगति प्रवेशोऽभूत्। तेषां नाम्नी स्तः एके तु आचार्याः प्रमोदजैनगुरवः, अपि च द्वितीये वर्तन्ते श्रीशिखरचन्द्रजैनगुरवः। तर्हि उभयोः अपि महान्तः तत्र उपकाराः मम जीवने वर्तन्ते, ययोः उपकारवशादेव अत्र संस्कृतजगति प्रवेशोऽभूत्। अनन्तरं तेषां मार्गदर्शने एव यथा मया अभ्यासः कृतः तद्वरैव पुनः संस्कृते मम रुचिः इतोपि वर्धते तरां स्म। भवन्तः मुमुक्षु आश्रमे पाठयन्ति। मुमुक्षु आश्रमे प्रायः छात्राः मुमुक्षवः भवन्ति। तेषां कृते कथं संस्कृतस्य उपयोगिता वर्तते, कथं प्रासङ्गिकता वर्तते संस्कृतस्य? अवश्यम्। अयं प्रश्नः प्रायशः समेषामपि सामाजिकानामपि भवति, यदस्माभिः मोक्षावाप्तये केवलं शरीरात्मनोः भेदज्ञानमेव कर्तव्यं। तद्भवति चेत् स्वयमेव रागादीनां कषायाणां दुःखकारणभूतानां दोषाणां च अभावः साध्यते। तद्भवति चेत् अस्माकं मुमुक्षा साक्षात् मोक्षमेव नयति। अतः तद्विहाय अस्माभिः किमर्थं शास्त्राणाम् अध्ययने कष्टादिकं विधातव्यमिति। तत्र उत्तरद्वयम् अहम् इतः दातुम् इच्छामि। सर्वप्रथमं तु अस्माकं जीवने ध्यानमेव सर्वश्रेष्ठं कार्यं, परन्तु यथा शास्त्रे प्रोक्तम् अपि च दृश्यते यत् ध्यानस्य अभ्यासः तथा सरलतां न नेतुं शक्यते प्रारम्भिक अवस्थायां। यदि मया उच्यते यत् इदानीमत्रैव स्थित्वा वानरस्य ध्यानं मा करोतु इति, तर्हि साक्षात् एकनिमेषपर्यन्तमपि तस्यैव ध्यानं भविष्यति। तर्हि यद् निषिद्धं तस्यैव ध्यानं भवति। अपि च अत्यन्तम् एकान्तस्थाने अपि उपविश्य एकः तपस्वी यावत् किञ्चिदपि प्रयासं कुर्यात्, परन्तु अन्ये विषयाः तत्र मनसि आयान्ति एव। अपि च सर्वैः अपि श्रावकैः आजीवनं ध्यानं न कर्तुं शक्यते। अतः तद्विहाय अन्यत् किं कर्तव्यं, तत्र विकल्पद्वयं। तत्र जैनशास्त्रेषु उक्तं शुभरागः अशुभरागः वा। शुभरागः शास्त्राध्ययनं, जिनेन्द्रपूजा, जिनेन्द्रभक्तिः, शुद्धमाचरणम्। अपि च अशुभरागः पञ्चेन्द्रियेषु नवपञ्चेन्द्रियविषयेषु तत्र आसक्तिः। तद्भवति चेत् यथा मदोन्मत्तस्य पुरुषस्य
न किञ्चित् साधयितुं शक्यं तथैव विषयान्धस्य पुरुषस्यापि धर्मप्रवेशः न सम्भवति। अतः यथोक्तम् इष्टोपदेशग्रन्थे वरं व्रतैः पदं दैवं नाव्रतेर्बत नारकं छायातपस्थयोर्भेदः प्रतिपालयतोर्महान्। तर्हि प्रतिपालयतोः द्वयोः जनयोः छायस्थस्य तपस्थस्य च द्वयोः मध्ये महान् भेदः। तथैव यावत् ध्यानदशां न प्राप्नुमः तावत्पर्यन्तं शास्त्राध्ययनादिकम् एव वरम्, यतोहि तस्यामेव भूमिकायाम् अग्रे पुनः आत्मनः स्थिरीकरणं सम्भवति। सत्यम्। द्वितीयं, प्रायः वैदेशिकैः आत्मनः सत्ता एव न स्वीक्रियते। भारतीयदर्शनेषु एव शरीरम् आत्मा च द्वयोः भेदः एव वर्तते इति स्वीक्रियते। तस्य सर्वम् अपि मूलं वर्तते शास्त्रम्। अतः शास्त्रेषु किं निबद्धं, किं मूलरूपेण लिखितम् इति अवश्यमेव अस्माभिः अध्येतव्यम्। अतः शास्त्राध्ययनम् अवश्यमेव सर्वैः मुमुक्षुभिः आवश्यकम्। तदर्थमेव इमे समेऽपि मुमुक्षवः अत्र आगत्य शास्त्राणि अधीयते। एवं बहु सम्यक् प्रतिपादितं महोदयेन। सम्प्रति अन्तिमोऽयं प्रश्नः, भवन्तः आध्यात्मिकपथि वर्तन्ते, तर्हि कथम् आध्यात्मिकयात्रायां संस्कृतस्य उपयोगिता वर्तते? यथा मया पूर्वमेव उक्तं, ध्यानम् अस्माकं परममेव ध्येयं वर्तते। अतः तद् आचर्यते चेत् वरं, नो चेत् शास्त्राध्ययनमेव अस्माकं द्वितीयः उपायः वर्तते। तत्रापि यदा ध्यानमग्नाः भवामः तत्र आत्मनः एव चिन्तनं कर्तव्यं खलु। परन्तु आत्मनः चिन्तनं कदाचित् शतेन प्रकारैः सम्भवेत, परन्तु अनन्तरम् इतोपि विकल्पाः तत्र न भवन्ति। यथा अहं ज्ञानमयः, अपि च इतोपि आत्मा कीदृशः, तर्हि सुखमयः, इतोपि कीदृशः, शरीरात् भिन्नः, तर्हि विकल्पाः कदाचित् समाप्तिं गच्छन्ति। तत्र ध्यानमग्नस्य पुरुषस्य कृते अन्यः उपायः एव न अवशिष्यते यदि तस्य शास्त्राध्ययनं नास्ति। शास्त्राध्ययनम् अस्ति चेत् तदा किं कर्तुं शक्यते, यदि मम ध्यानम् अन्यत्रापि कुत्रचित् गतं चेत् तदानीमेव साक्षात् शास्त्रस्य आधारेण एकैकं कृत्वा भिन्नानां शास्त्राणाम् अध्ययनेन चिन्तनेन तत्र पुनः आत्मानं प्रति वयम् आगन्तुं शक्नुमः। यथा एकस्य कर्ता न तथा परस्य चितिद्वयोर्द्वाविति पक्षपातौ यस्तत्त्ववेदीच्युतपक्षपातस्तस्यास्ति नित्यं खलु चिच्चिदेव। तर्हि कदाचित् अहं कर्ता, तर्हि कया अपेक्षया अहं कर्ता, अहं कस्य कर्ता न इति। अन्यस्य अकर्ता नाम अन्यया अपेक्षया अहम् अकर्ता, तर्हि अहं किमर्थम् अकर्ता, कीदृशोऽहम्। तथैव एकस्य बद्धो न तथा परस्य, अहं बद्धः, कर्मभिः बद्धः, परन्तु कर्मभिः बद्धः सन् अपि अहम् इदानीमेव अबद्धो नाम किम्, इदानीं कर्माणि आयान्ति, आगच्छन्ति, परन्तु आत्मनः स्वरूपे ते न प्रविशन्ति। प्रवेशो भवति चेत् ते आत्मत्वं प्राप्नुयुः, परन्तु न प्राप्नुवन्ति इति कृत्वा ते भिन्नः एव स्वस्वरूपे तिष्ठन्ति। आत्मा भिन्नः एव स्वस्वरूपे तिष्ठति। यथा एका रज्जु एकस्याः गोः तत्र किं ग्रीवायामेव बध्यते चेत् सा रज्जुः रज्जौ एव बध्यते, न तु गवि, न तु तत्र ग्रीवायाम् इति। तथैव कर्माणि आगच्छन्ति, जीवेन सह तिष्ठन्ति, परन्तु जीवे तेषां प्रवेशः नास्ति, अतः अहम् अबद्धः एव इति ज्ञायेत। तर्हि एवं प्रकारेण शास्त्रस्य आधारेण अस्माकम् अध्यात्मविचाराः इतोपि वृद्धिं गच्छन्ति। पौनः पुण्येन ध्यानं कर्तुं तत् साधनरूपेण तिष्ठति। कदाचित् बाधकमपि भवति, परन्तु यथा मिश्रिभोजनेन नाम यदि गर्दभाः नाम मृत्युं गच्छन्ति चेत् सज्जनाः तत् शर्करा सेवनं न त्यजन्ति इति प्रसिद्धा एका उक्तिः वर्तते। अतः सम्यक् पथि गच्छन् अपि यदि कोऽपि पतति चेत् तत्र मार्गस्य दोषः नास्ति, पुरुषस्य एव दोषः। तथैव शास्त्राणाम् अध्ययनवशात् यदि कोऽपि मानं प्राप्नोति चेत् तत्र पुरुषस्य एव दोषः, न शास्त्राध्ययनस्य। शास्त्राध्ययनस्य फलं तु पौनःपुण्येन तत्र भेदविज्ञानं प्रति एव, मोक्षं प्रति एव तत्र जीवस्य प्रोत्साहनम् इति। अतः शास्त्राध्ययनम् अवश्यमेव अध्यात्मनि साधनरूपेण तिष्ठति। सत्यं महोदय, बहु समीचीनं। ज्ञानदीप प्रज्वालितवते मन्थन महोदयाय धन्यवादाः। भवन्तः स्वकीयम् अमूल्यमपि नैजं समयं कल्पितवन्तः, एतदर्थम् आकाशवाणी पक्षतः धन्यतावचांसि आविष्क्रियते। धन्यवादाः। अवश्यमेव भवदीयानां
संस्कृतनिष्ठानां जनानां वशादेव इयं भाषा आदेशं प्रसिद्धिं प्राप्नोति। अतः भवद्भ्यः संस्कृतप्रचारकृद्भ्यः अपि बहवः तत्र धन्यवादाः ज्ञाप्यन्ते। अवश्यमेव मुमुक्षु आश्रमे आगत्य भवन्तः शास्त्रस्य अस्य ज्ञानयज्ञस्य लाभं गृह्णन्तु इति निवेद्य अहमपि धन्यतां तत्र ज्ञापयामि इति। धन्यवादाः। प्रिय प्रेक्षकाः, चलामस्तावत् अग्रिमे संस्कृत दिग्दर्शन प्रभागे, यत्र सुरेशचन्द्र शर्मा श्रावयति विश्वे संस्कृतस्य विकासाय प्रसाराय च प्रचाराय च अनुष्ठितान् कार्यक्रमान् वार्तारूपेण। जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालये रामानन्दाचार्य जयन्ती समारोहः समायोजितः। समारोहेऽस्मिन् अध्यक्षतां कुर्वन् कुलपतिवर्याः प्रोफेसर मदन मोहन झा महोदयाः प्रतिपादितवन्तः यत् मध्यकालीन भक्ति आन्दोलने जगद्गुरु रामानन्दाचार्येण भारतीय समाजे धार्मिकाधारे समरसता समानता एकता भावाः स्थापिताः। समारोहस्य संयोजकः शास्त्री कौशलेन्द्रदासः प्रोक्तवान् यत् राजस्थान मंत्र प्रतिष्ठानस्य निदेशकाः डॉक्टर देवेन्द्र कुमार शर्माणः वैदिक मंत्रैः रामानन्दाचार्यस्य प्रतिमायाः पूजनं कारितवन्तः। धन्यवाद ज्ञापनं विश्वविद्यालयस्य उपकुलसचिवः सुभाष शर्मा प्रकटितवान्। समारोहेऽस्मिन् नैके शिक्षकाः छात्राश्च समुपस्थिताः आसन्। भोः बालाः, जानन्ति एव भवन्तः यत् अधुनैव स्वामी विवेकानन्दवर्यस्य जन्मजयन्त्याः अवसरे राष्ट्रेण युवदिवसः आचरितः। अतः एतस्मिन् शुभावसरे कार्यक्रमस्य अग्रे बालवल्लरी प्रभागे भवतां ज्ञानवर्धनाय साधना शर्मा प्रस्तौति स्वामी विवेकानन्दवर्यम् आधृत्य एकां कथाम्। बालाः, अद्य अहं स्वामी विवेकानन्दस्य कथां श्रावयामि। एकदा भारतीयः महापुरुषः स्वामी विवेकानन्दः अमेरिकादेशं गतवान्। तत्र शिकागो नगरे धर्मसभा आसीत्। सभायां बहवः विद्वांसः ग्रन्थाः आसन्। अन्येषां देशानां ग्रन्थाः उपरि स्थिताः, किन्तु भारतस्य ग्रन्थः अधः स्थापितः। स्वामी विवेकानन्दः दृष्ट्वा न किमपि अवदत्, तथापि सः शान्तः भूत्वा मञ्चम् आरुह्य उवाच, मम अमेरिकीयाः भ्रातरः भगिन्यश्च। एतत् श्रुत्वा सर्वे जनाः करतलवादनम् अकुर्वन्। ततः सः भारतस्य ज्ञानस्य विषये उक्तवान्, भारतीयः ग्रन्थः अथः यतो हि सर्वेषां ज्ञानानाम् आधारः। तर्हि बालाः, ज्ञानं वस्तुतः अहङ्कारे नास्ति, अपि तु प्रेम्णि वर्तते। समीचीना एषा कथा। प्रियाः श्रोतृवृन्दाः, अग्रिमः प्रभागो अस्ति एकं भारतं श्रेष्ठं भारतमिति, यस्मिन् प्रभागे मम सहयोगिनी सुषमा कुमारी श्रावयति ऐक्यभावयुतासु भाषासु नानाविधवाक्यानि। प्रथमं वाक्यमस्ति, भारतदेशस्य दक्षिणभागे केरलप्रदेशो विराजते। भारतदेश के दक्षिण भाग में केरल राज्य विराजमान है। हरियाणवी में भारत के दक्षिण में केरल पड़े है। द्वितीयं वाक्यमस्ति, अस्य प्रदेशस्य राजधानी तिरुवनंतपुरम अस्ति। इस प्रदेश की राजधानी तिरुवनंतपुरम है। हरियाणवी में जिसकी राजधानी तिरुवनंतपुरम है। तृतीयं वाक्यमस्ति, अस्य पश्चिम भागे अरब सागरः स्थितोऽस्ति। इसके पश्चिम भाग में अरब सागर है। हरियाणवी में इसके पश्चिम में अरब सागर पड़े है। चतुर्थं वाक्यमस्ति, अस्य प्रदेशस्य पूर्वभागे वन संपदा पूर्णाः पर्वताः सन्ति। धन्यवादाः। अस्तु श्रोतारः, आगता अस्ति गमनवेलाधुना, किन्तु आगामी सप्ताहे पुनर्मिलिष्यामः। तावत्पर्यन्तं भवन्तः सर्वे स्वीय जिज्ञासां प्रतिपृष्टि प्रक्रियाम् अस्मभ्यं प्रेषितुं शक्नुवन्ति। अस्माकं ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com इति। अस्तु तर्हि सम्प्रति अनुज्ञापयन्तु। अङ्कसमापनाय मङ्गलमस्तु। नमो नमः।